श्रीगुरुभ्यो नमः हरिः ओम् गणपतियुक्तामहे नविष्टवेदान्तमभद्रमश्यो ये जराजस्वरक्षणागच्छन्मत्नोतिरिद्धीरसादः आत्मानं पूजाद्रव्यान्तं प्रोक्ष्य अपवित्रपवित्रो वा आत्मावस्थाङ्गतोऽपि वा यत्मरेत् पुण्डरीकाक्षं भवाभ्यन्तरस्तुतिः पुण्डरीकाक्षाय नमो नमः। ओम आग्नेयकेशवाय स्वाहा, ओम नारायणाय स्वाहा, ओम माधवाय स्वाहा, ओम गोविन्दाय नमः, ओम विष्णवे नमः, ओम भूताय नमः, ओम केशवाय नमः, ओम वामनाय नमः, नमः ओम जय गणेश जय गणेश जय गणेश रक्ष माम् अकिञ्चनादिमर्जनं चिरञ्जनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं जय गणेश जय गणेश पाहि माम् जय गणेश रक्ष माम् जय गणेश पाहि माम् जय गणेश रक्ष माम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय चिन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं जय गणेश पाहि माम् जय गणेश रक्ष माम् जय गणेश पाहि माम् जय गणेश रक्ष माम् महागणेश पञ्चरत्नमादरेण योन्वः प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिम् अभ्युपैति सोचिरा जय गणेश पाहि माम् जय गणेश रक्ष माम् जय गणेश पाहि माम् जय गणेश रक्ष माम् जय गणेश पाहि माम् जय गणेश रक्ष माम् ఘోర తపంబునర్చెను. అతని తపమునకు మెచ్చి ఈశ్వరుడు ప్రత్యక్షమై వరంబు కోరుకోమనగా గజాసురుడు పరమేశ్వరుని స్తుతించి, స్వామి, మీరు ఎల్లప్పుడూ